मुहूर्तात् मुहूर्तात् संगमुत्सृज्य गतवान् अभयं हरिं तवापि एतरिहि कौरव्या सप्ताहं जीवितावधिः उपकल्पय तत्सर्वं यत्तावत् साम्प्रदायिकम्। अतः शुकाचार्यः वदति, हे कौरव्या, कुरुकुलोत्पन्नः भवान् कुरुकुलोत्पन्नः असि, अतः हे कुरुकुलोत्पन्न कौरव्या इति उच्यते। हे कौरव्या, तव तु तदपेक्षया कट्वाङ्गस्य आयुः केवलं मुहूर्तमात्रम् आसीत्। अथापि सः किं कृतवान्? सर्वं परित्यज्य भगवती मनः निधाय विशेषरूपेण भगवत्कथां श्रुतवान्। अतः कट्वाङ्गस्य मोक्षः सम्पन्नः, मोक्षः उपलब्धः। परन्तु तव तु तदपेक्षया अधिकम् आयुः अवशिष्टमस्ति। सप्ताहदिनपर्यन्तम् आयुः अवशिष्टमस्ति। अतः तद्भागवतश्रवणादिना सार्थकं कुरु इति इदानीं वदति। तवापि एतर्हि कौरव्यः सप्ताहं जीवितावधिः। एतर्हि एतर्हि इत्यस्य अर्थः कः? एतर्हि इत्यस्य इदानीम् इत्यर्थः। इदानीं सप्तानाम् अह्नां समाहारः सप्ताहं। सप्ताहं कालः, जीवितावधिः, आयुषः इयत्ता कियत्पर्यन्तं वर्तते? जीवितावधिः सप्ताहपर्यन्तं वर्तते। यत्तावदायुः तत्सर्वमपि साम्प्रदायिकम् इति वर्तते। साम्प्रदायिकं नाम साम्प्रदाय उत्तरकालः, अर्थात् साम्प्रदायः इत्यस्य उत्तरकालः इत्यर्थः, अर्थात् मुक्तिकालः इत्यर्थः। तत्सम्बन्धी यथा भवति तथा तावन्तं कालं हरिचरणस्मरणगोचरम् उपकल्पय। तावन्तं कालं मुक्तिगमनपर्यन्तं, मुक्ति लाभपर्यन्तं हरिचरणस्मरणगोचरम् उपकल्पय इति उच्यते। तत्सर्वम् उपकल्पय। भागवताकर्णने, भागवतस्य आकर्णने, भागवतस्य श्रवणे मनः करोतु इति अत्र तात्पर्यम्। एवञ्च भागवतस्य आकर्णने तात्पर्यं कुरु इत्यर्थः। साम्प्रदायः इत्यस्य अर्थः कः? साम्प्रदायस्तु संग्रामे आपदागामि कालयोः इति वर्तते। अभिधानं यादवकोशे, यादवः इति कश्चन कोशः वर्तते। यादवकोशे एवमुक्तं। किमुक्तं? साम्प्रदायस्तु संग्रामे। साम्प्रदायः इत्यस्य एकः अर्थः संग्रामः इत्यर्थः। अपरः अर्थः आपद आगामि कालयोः। आपत्कालः आगामि कालः इत्यर्थः वर्तते। अतः आपत्कालस्य साम्प्रदायः इति अर्थः। साम्प्रदायः इत्यस्य आगामिकालः इत्यर्थः। अत्र यदि आगामिकालः, आगामिकालः कः? मुक्तिकालः। एवञ्च मुक्तिकालपर्यन्तं भवान् तत्सर्वम् उपकल्पय, अर्थात् हरिचरणस्मरणगोचरम् उपकल्पय। भागवतश्रवणाय तत्कालम् उपकल्पय इत्यर्थः अत्र। एवञ्च मरणलक्षण आपत्काले अथवा आपत्कालः इति यदि अर्थः स्वीक्रियते तदानीं मरणलक्षण आपत्काले हरिचरणस्मरणं यथा भवति तथा तावन्तं कालं भागवताकर्णनं करोतु, कुरु इति वा अत्र अर्थः भवति। अतः तवाप्येतर्हि कौरव्य सप्ताहं जीवितावधिः
उपकल्पय तत्सर्वं यत्तावत् साम्प्रदायिकम् इति। यत्तावत् साम्प्रदायिकं तत्सर्वम् उपकल्पय। अर्थात् हरिचरणस्मरणं यथा भवति तावन्तं कालं भागवतश्रवणे मनः समाधीयताम् इत्यर्थः। अन्तकाले तु पुरुषः आगते गतसत्त्वसः। अन्तकाले तु पुरुषे आगते गतसत्त्वसः छिन्द्यादसङ्गशस्त्रेण स्पृहां देहेऽनुये च तम्। इदानीम् उच्यते, इदानीं कथं भागवतस्य श्रवणं कर्तुं शक्यते? अहं तु राजा अस्मि, राज्यभारं मया करणीयं भवति इति चेत् तथा नास्ति। अन्तक मरणकालं ज्ञात्वा हरिस्मरणम् इच्छतः पुरुषस्य वैराग्यम् आवश्यकं भवति। यदि हरिस्मरणम् अन्त्यकाले मम भवेत् इति यदि मम अस्माकं मनसि इच्छा इति वर्तते चेदेव वैराग्यं सम्पादनीयम्, अन्यथा मास्तु। प्रपञ्चे बहुकोटिजनाः सन्ति, सर्वेषां मनसि मरणकाले सन्निहिते सति सर्वेषां मनसि अस्माकं मोक्षः भवेत् इति इच्छा एव न भवति किल। अतः तेषां प्रति वैराग्यस्य उपदेशः न। यस्य पुरुषस्य मरणकाले सन्निहिते सति यस्य पुरुषस्य मनसि मम मोक्षः भवेत् इति इच्छा भवति, प्रादुर्भवति, तत्पुरुषम् उद्दिश्य एतदुच्यते। तदानीम् एवं चेत् इदानीं मरणकालः सन्निहितः, अस्मिन् काले तव इच्छा का? मम मोक्षः भवेत्, अन्यत् सर्वमपि न भवेत्, केवलं मोक्षेच्छा वर्तते। यदि तव इच्छा वर्तते तर्हि वैराग्यं समाश्रयतु इदानीमेव। पुत्रस्य चिन्ता मास्तु, पतिः वर्तते तस्य चिन्ता मास्तु, गृहादिकचिन्ता मास्तु, किमपि चिन्ता मास्तु। केवलं यदि मोक्षापेक्षा वर्तते तर्हि वैराग्यं समाश्रयतु। अर्थात् सर्वस्मादपि संगः परित्यजनीयः। तदेव उच्यते। अन्तकाले तु पुरुषे आगते आगते हे पुरुषा इत्यपि वर्तुं शक्यते। आगते स्वतः परतो वा ज्ञाते सति अन्त्यकालः सन्निहितः इति गतसाध्वसः। गतसाध्वसः इत्यस्य साध्वसं नाम किं? साध्वसं नाम भयम् इत्यर्थः। गतसाध्वसः, गतं साध्वसं यस्य सः गतसाध्वसः। गतसाध्वसः अर्थात् देहनाश भयरहितः सन् पुत्रादि स्नेहलक्षणः संगः। गतसाध्वसः छिन्द्यादसङ्गशस्त्रेण स्पृहां देहेन ये च तम् इति उक्तम्। अनन्तरं पुत्रादिस्नेहलक्षणः संगः इत्युच्यते। अतः छिन्द्याद असङ्गशस्त्रेण, एवञ्च संगः न भवेत्, तद्विरोधी विवेकज्ञानलक्षणः असङ्गः। विवेकज्ञानम् असङ्गः इत्युच्यते। मरणकाले सन्निहिते सति विवेकज्ञानं गृहीत्वा, विवेकज्ञानं नाम किम्? विवेकज्ञानं नाम संगराहित्यज्ञानम्। संगज्ञानं नाम किम्? पुत्रगृहादिषु या इच्छा वर्तते, स्नेहः वर्तते, लोके विषयपदार्थेषु यश्च स्नेहः रागः वर्तते, स तु संगः इत्युच्यते। संगाभावः असंगः विवेकः इति उच्यते। एवञ्च संगराहित्यलक्षणः
तादृशज्ञानमेव विवेकज्ञानमेव असङ्गः इति उच्यते। एवञ्च असङ्गशस्त्रेण दृढेन चित्वा, भगवद्गीतायां तदेव उक्तं किल, असङ्गशस्त्रेण दृढेन चित्वा असङ्गाख्यम् एकं शस्त्रं स्वीकृत्य दृढेन संसारबन्धनं छित्त्वा मोक्षं प्राप्नुयात् इति उक्तवान् श्रीकृष्णः। तदेव उक्तवान्, अत्रापि तदेव उच्यते। एवञ्च असङ्गशस्त्रेण स्पृहां देहे अनु ये च तं, तेन शस्त्रेण तं देहम् अनुये स्त्रीपुत्रादयः तेषु च स्पृहां छिन्द्यात्। अर्थात् असङ्गाख्य वैराग्याख्य शस्त्रं स्वीकृत्य सर्वत्र विरागं प्रदर्शयन् भवान् किं करणीयं, सर्वत्रापि सम्बन्धः छेदनीयः, सम्बन्धः न भवेत्, प्रथमतः तत्करणीयम् इति उच्यते। अर्थात् सन्न्यासस्वीकारः अन्त्यकाले पुरुषो वा भवतु स्त्री वा भवतु यः कोऽपि भवेत्, यदि मोक्षेच्छा वर्तते तस्य अन्त्यकाले सन्निहिते सति तदानीम् अहं सन्न्यस्तोऽहं सन्न्यस्तोऽहं सन्न्यस्तोऽहम् इति उच्चस्वरेण यदि वदति तर्हि तस्य सन्न्यासः तदानीमेव। विशेषरूपेण क्रियादिकं मुण्डनादिकं करणीयम्, अथवा अन्यान्यस्य परित्यागः, उपवासादिकं, यज्ञयागादिकम् इत्येतत् सर्वं मास्तु। सन्न्यासस्वीकारो नाम कः? केवलं मनसा प्रामाणिकरूपेण मनसा अहं सन्न्यस्तः, सर्वस्मादपि अहं सन्न्यस्तः, सर्वत्र मम इच्छा नास्ति, वैराग्यं समश्रितवान् अहम् इति यदि भावना भवति तर्हि सन्न्यासः। तद्विहाय तत् वस्त्रं यदि रक्तवस्त्रं भवति, वस्त्रं रक्तं भवति, रागः गतो वा, मुण्डनं शिरसि जातं, मुण्डनं नाम किं? मुण्डनं नाम एवं केशराहित्यं, मुण्डनं शिरसि उपरि जातम्, अन्तः किं सम्बन्धः नष्टो वा? नैव नष्टः। वस्त्रं किं कथं जातं? शुभ्रवस्त्रं श्वेतवस्त्रं विसृज्य पीतवस्त्रं वा रक्तवस्त्रं वा धृतवान्, वस्त्रं वस्त्रान्तरं स्वीकृतं, परन्तु सम्बन्धः त्यक्तो वा? नैव त्यक्तः। एवं चेत् सन्न्यासः नास्ति। अन्येषां दर्शनार्थं वस्त्रादिकं स्वीक्रियते, यदि मनसि वैराग्यं न भवति तर्हि सः सन्यासी न भवति। अतएव उच्यते सुमध्वविजये काव्ये, यदा विरक्तः पुरुषः प्रजायते तदैव सन्यास विधिः श्रुतौ श्रुतः। सन्यास विधिः श्रुतौ श्रुतः। वेदेषु सन्यासस्य अयमर्हो भवति इति उक्तं वेदेषु। कः सन्यासस्य अर्हः भवति? यदा विरक्तः पुरुषः प्रजायते, यदा पुरुषः विरक्तः भवति, सर्वस्मादपि वैराग्यं यदा उपगच्छति सः, तस्य भोजनेच्छा नास्ति, विशेषरूपेण प्रतिदिनं एतदेव खादनीयम्, एतदेव मम इच्छा वर्तते। यदि एक पात्रपर्यन्तं यदि क्षीरं न भवति तर्हि अहं न जीवितुम् इच्छामि इति तत्र इच्छा वा, पत्नी पुत्रादिषु वा गृहादिषु वा यदि इच्छा भवति तर्हि वैराग्यं नास्ति इत्यर्थः। अतः वैराग्यं नाम स्नेहराहित्यं, संगराहित्यं, एवञ्च विवेकलक्षणज्ञानं यदा जायते तदैव असङ्गः इत्युच्यते।
असङ्गशस्त्रेण दृढेन चित्वा इति उक्तम्। अतः असङ्गाख्यशस्त्रं स्वीकृत्य संसारस्य बन्धः यः वर्तते तस्य छेदनम् आवश्यकम्। तदानीमेव सः पुरुषः सन्न्यासस्य अधिकारी भवति। यदि वैराग्यं नास्ति कुतो वा सन्न्यासः स्वीकरणीयः? एवमेव जीवितुं न शक्यते वा? शक्यते। सन्यासी भूत्वा प्रतिदिनं मम प्रति एतावत् अन्नम् आवश्यकं, घृतम् आवश्यकं, सर्वम् आवश्यकमेव। यदि न भवति तर्हि मम क्रोधः जायते। एवं चेत् कथं सन्यासः भवति? यदि सर्वत्र आहारपदार्थेषु स्त्री इत्यादि भोगपदार्थेषु यदि तस्य इच्छा वर्तते तर्हि यदि विरागः नास्ति तर्हि कथं वा सः सन्यासी भवति? केवलं वस्त्रमात्रेण दर्शनमात्रेण सन्यासलक्षणं वर्तते। अन्ततो गत्वा वैराग्यं यदि न भवति सः सन्यासी न भवति। एतदेव उच्यते। अतः सन्यासित्वं वर्तते किल अतीव कठिनम्। अत एव उच्यते मरणकाले सन्निहिते तदानीमपि अस्माकं मनसि न जायते। एकघण्टानन्तरं कश्चन पुरुषः मरणं गच्छति इति वैद्याः वदन्ति। तदानीमपि सः पुरुषः बान्धवान् आहूय एतत् करोतु मम गृहं वर्तते किल तद् द्वितीयपुत्राय दातव्यम्, अन्यत् गृहं वर्तते तत् प्रथमपुत्राय दातव्यम् इत्यादिकमेव वदति। एकघण्टानन्तरं मरणं गच्छति। तद्वाक्यानुसारेण अत्र किमपि कार्यं न भवति। अथापि तस्य तस्मिन्नपि काले तस्य वैराग्यं न सञ्जातम्। अतः मरणकाले सन्निहिते सति यदि भवतां मोक्षेच्छा वर्तते तर्हि तदानीं प्रथमतः वैराग्यं स्वीकरणीयम्। अर्थात् सर्वत्र असङ्गः भवेत्। अतः मया उक्तं तद्दिने। अतः अस्माकं शास्त्रे किमुक्तं नाम काशीप्रदेशे स्थितोऽपि जनः काशीदेशे वाराणसी इति वर्तते किल, वाराणस्याम् अथवा वाराणस्याम् अस्माकं यदि गृहं भवति, गंगा समीपे यदि अस्माकं गृहं भवति तर्हि मरणकाले सन्निहिते सति तस्य गृहस्य त्यागः, अन्यत्र गन्तव्यम्, अन्यत्र गत्वा मरणं प्राप्नुयात्, तत्र मरणं न भवेत्। कुतः न भवेत्? इच्छा आगच्छति, हे मदीयम् एतत् गृहं, मज्जनाः अत्र वर्तन्ते इति पुनः अन्त्यकालेऽपि स्नेहस्य अवकाशो भवति। अतः यदि अन्ततो गत्वा यदि पूर्णरूपेण मनसि दृढरूपेण यदि मनसि मोक्षेच्छा भवति चेत् तर्हि प्रथमतः किं करणीयं? गृहस्य त्यागः करणीयः। सः अयोध्या भवतु, काशी भवतु, प्रयागो वा भवतु, यः कोऽपि उत्तमप्रदेशः अस्मदधीनः स्यात्, परन्तु तद्देशं विहाय अन्यत्र गच्छेत् इति उच्यते। कुतः? वैराग्यसम्पादनार्थम्। तदेव उच्यते छिन्द्यादसङ्गशस्त्रेण स्पृहां देहे अनु ये च तम्। तदेव उक्तं तं देहं अनु ये, तं देहम् अनुसृत्य ये वर्तन्ते, के वर्तन्ते? स्त्रीपुत्रादयः। तेषु च स्पृहां छिन्द्यात्, असङ्गशस्त्रेण वैराग्यं समाश्रित्य तेषु स्पृहां छिन्द्यात्, अर्थात् तेषु स्नेहः न करणीयः, स्नेहस्य छेदः भवेत् इति उच्यते।
तवाप्येतर्हि गौरव्य सप्ताहं जीवितावधिः उपकल्पयत सर्वं यत्तावत् साम्प्रदायिकम् अन्तकाले तु पुरुषागते गतसद्वतः छिन्द्यादसङ्गतत्वेन स्पृहां देहे अनुये च तम् देहे इति वर्तते देहम् इति कुत्र क्वचित् वर्तते देहे स्पृहां त्यजेत् इति तथा भवति अनेन किं तन्मोक्षसाधनं यन्मया अवशिष्टेन आयुषा सम्पादनीयम् इति राज्ञः प्रश्नः अतः प्रथमसाधनं तावत् वैराग्यम् प्रथमसाधनं किं मोक्षस्य वैराग्यं तदेव उक्तम् अथ अधिकारप्राप्त्यनन्तरम् अधिकारो नाम कः इति चेत् शमदमादि साधन संपत् वैराग्यम् इहामुत्र फलभोग विरागः इति उक्तम् अनेन यत् कर्तव्यं नृभिः प्रभो इति प्रश्नस्य उत्तरम् इदानीम् उक्तं भवति पूर्वम् अयं प्रश्नः कृतः तस्य उत्तरम् इदानीं दीयते आगते स्वतः परतो वा अवगते सति इत्यर्थः आगते इत्यस्य अवगते सति इत्यर्थः अत्र आगते नाम आगमनम् इति नार्थः अवगते अवगमनं नाम ज्ञानम् इत्यर्थः ये ये गत्यर्थकाः ते ते ज्ञानार्थकाः इति वर्तते अतः आगते सति इत्यस्य अवगते सति इत्यर्थः गतसाध्वसः गतम् अपगतं साध्वसं यस्य सः मरणभयं यस्य गतं सः गतसाध्वसः मम मरणभीतिर्नास्ति इति मरणभयं त्यक्त्वा देहगेहादि स्नेहः संगः तद्विरोधी नित्यानित्यवस्तु विवेक निश्चयः असंगः तेन च शस्त्रेण स्पृहां सर्वत्र गृहदेहादिषु पत्नी पुत्रादिश्च स्नेहं स्पृहां आसक्तिं देहमनु ये स्त्रीपुत्रादयः तेषु च स्पृहां छिन्द्यात् इति उक्तम् अनन्तरं गृहात् अनन्तरं किम् उच्यते अनन्तरं किं करणीयम् इदानीं सर्वत्र स्नेहः त्यक्तः असङ्गशस्त्रेण दृढेन चित्वा इति उक्तम् अनन्तरं किं करणीयम् इति चेत् गृहात् प्रव्रजितो धीरः पुण्यतीर्थजलाप्लुतः शुचौ विविक्त आसीनो विधिवत् कल्पितासने तदुक्तम् अनन्तरं किं करोतु इत्याह गृहात् प्रव्रजितः सन्यासलक्षणं वैराग्यं प्राप्तः सन् सः धीरः प्रतिबन्धक निवर्तन समर्थः पुण्यतीर्थजलाप्लुतः गृहं परित्यज्य अन्यत्र गच्छेत् प्रथमतः किं करणीयं गृहस्य त्यागः गृहं परित्यज्य अन्यत्र गन्तव्यं कुत्र गन्तव्यं पुण्यतीर्थजलाप्लुतः एवञ्च भागवतादि पुण्यशास्त्र जलस्नातः इत्यर्थः तीर्थशब्दस्य शास्त्रम् इत्यर्थः वर्तते अतः पुण्यतीर्थजलाप्लुतः इत्यस्य पुण्यक्षेत्रेषु यत् तीर्थं वर्तते या नदी वर्तते तत्र स्नानेन शुद्धो भूत्वा इति एकः अर्थः अथवा पुण्यतीर्थपूर्तः तीर्थम् इत्यस्य पुण्यं च तीर्थं च पुण्यतीर्थं किं तत् पुण्यतीर्थं नाम शास्त्रं भागवतादि शास्त्रम् एवञ्च भागवतादि पुण्यशास्त्र जलं यद्वर्तते तेन स्नातः सन् शुचौ विभक्त आसीनः गंगादि पुण्यतीर्थ जलस्नातो वा निर्धूत बाह्याभ्यन्तरमलः बाह्यमलः गंगास्नानेन बाह्यमलः नश्यति आंतरिक अज्ञानाख्य मलोपि गंगास्नानेन नश्यति अतः निर्धूत बाह्य आभ्यन्तरमलः सन् शुचो देशे विविक्ते शुचो दोषे तदेव उक्तम् विविक्तदेशसेवित्वम् अरतिर्जनसंसदि इति
गीतायाम् एतदेव उक्तं। तदेव उच्यते शुचौ शुद्धे विविक्ते दुर्जन संसर्गरहिते प्रदेशे इत्यर्थः। यदि दुर्जनाः सन्ति तत्र न गन्तव्यम्। तत्र ध्यानार्थं यदि उपविशामः तर्हि तेषां विरोधः भवति, ते प्रतिबन्धकम् आचरन्ति। अतः दुर्जन स्पृष्टदेशं विहाय यत्र सज्जनाः भवन्ति अथवा जनाः एव यत्र न भवन्ति तादृश देशं प्रति गन्तव्यं। दुर्जन संसर्गरहिते देशे विधिवत् आसने उपविश्य, आसने नाम कल्पितासने, तदपि भगवद्गीतायाम् उक्तं नात्युत्थितं नातिनीचं चैलाजिनकुशोत्तरम् इति उक्तं। नात्युत्थितं नातिनीचं चेलाजिनकुशोत्तरं, चेल अजिन कुश एतद् उपरि उपरि संस्थाप्य कल्पितासने विधिवदासीनः भवेत्। तत्र गत्वा उपवेशः करणीयः। अर्थात् तत्र उपविशति सः पुरुषः। अन्यद्देशं प्रति गत्वा तत्र शुचि प्रदेशे तत्र एकं स्थानम् उपकल्प्य तत्र स्थातव्यम्। तत्र उपवेशः करणीयः। अनन्तरं किम्? अनन्तरं स्थिरासनस्य कृत्यं याः अभ्यसेन् मनसा शुद्धं त्रिवत् ब्रह्माक्षरं परं मनो यच्छेन् जितश्वासो ब्रह्मबीजम् अनुस्मरन् इति अनन्तरम् इदानीं ध्यानप्रकारम् इदानीं पुनः वदन्ति। अतः ध्यानं कथं करणीयं तदानीम् अनन्तरम् इति उच्यते। हरये नमः। आचार्य एकः प्रश्नः कृपया। सः अस्य श्लोकस्य न सम्बन्धः वर्तते, किन्तु प्रचारे वर्तते। भवन्तः श्रीमध्व सम्प्रदाय अनुयायिनः ये भक्ताः, ते यदा शिव उपासकान् अथवा काली उपासकान् मिलन्ति तर्हि तेभ्यः कथं प्रचारः, वैष्णवसिद्धान्तस्य प्रचारः कथं क्रियमाणः? कथं श्रुतं पुनः? नैव नैव, प्रश्नस्य अभिप्रायः कः इदानीम्? अभिप्रायः यत् कथं तेषां मनोपरिवर्तनं भवति कृष्णस्य अन्येषां मनः परिवर्तनं कथं भवति इति वा? अन्येषां देवता उपासकानां नैव, अस्माकं तत् कार्यं न। यद्यपि यदि तेषां मोक्षेच्छा वर्तते तर्हि तेषां प्रति उपदेशः करणीयः, श्रीकृष्णमन्त्रस्य उपदेशः करणीयः। यदि भागवतादिशास्त्रेषु तेषाम् आसक्तिर्वर्तते चेत् तदानीं भागवतस्य श्रवणं तैरपि करणीयं भवति। यदि अस्माकं मते यदि तेषाम् इच्छा नास्ति तर्हि अस्माभिः किमपि कर्तुं न शक्यते। तान् प्रत्यपि उपदेशः करणीयः। श्रीकृष्णः वर्तते, स तु भगवान् वर्तते, स एव रामः, स एव नरसिंहः, सः एव श्रीकृष्णः। अतः मरणकाले सन्निहिते सति वैराग्यं स्वीकृत्य अन्यदेशं प्रति गत्वा तत्र उपविश्य भागवतादिश्रवणं करणीयम् इति उपदेशं कर्तुं शक्यते। सर्वान् प्रति वैष्णवमन्त्रस्य उपदेशः करणीयः। यतः अस्माकं जीवः अयं कीदृशः जीवः इति अस्माकं ज्ञानं नास्ति। यदि सः उत्तमः जीवः भवति तर्हि अस्माकम् उपदेशं सः शृणोति। यदि सः उत्तमः न भवति तर्हि अस्माकम् उपदेशं नैव शृणोति, नैव अनुवर्तते, सः उपदेशस्य अनुवर्तनं नैव करोति। अतः अस्मन्मतरीत्या सः
उत्तमः इत्येव उच्यते। यदि उपदेशं श्रुत्वा तद्वदेव यदि अनुसरति तर्हि सः उत्तमः भवति। यदि न अनुसरति अस्माभिः अस्माकं किं करणीयम्? नास्ति। अतः वक्तव्यं सर्वान् प्रति एवं भागवतं शास्त्रं वर्तते। श्रीकृष्णः भागवते एवम् उक्तवान्, शुकाचार्यः एवम् उक्तवान् इति अस्माभिः यद् वक्तव्यं वर्तते तत्सर्वं वदनीयं, वक्तव्यं तत्सर्वं। यदि अनुसरन्ति श्रुत्वा तर्हि सन्तोषः, यदि न अनुसरन्ति कास्माकं हानिः, त्यजामः, तावदेव। बलात्कारो नास्ति। अतएव उच्यते अत्र अन्त्यकाले सम्प्राप्ते वैराग्यं स्वीकरणीयम्, सर्वत्र विरागः भवेत् इति उक्तम्। किं सर्वे जनाः एवं कुर्वन्ति वा? नैव कुर्वन्ति। मरणकाले सन्निहिते सति अतीव जीविताशा जागर्ति सर्वेषां। पुनः इतोपि मम जीवनं भवेत्, पुनः तत्र गन्तव्यम् आसीत्, मया पुनः लड्डुका न स्वीकृता वर्तते, पुनः अधिकं रूपेण लड्डुका खादनीयम् इत्येव इच्छा वर्तते। अतः सर्वेषां वैराग्यं नैव जायते। अतः एव भागवते किमुच्यते? यदि भवतः मोक्षेच्छा वर्तते तर्हि एव भवद्भिः वैराग्यं स्वीकरणीयम्। मोक्षेच्छा यदि वर्तते चेत् वैराग्यं स्वीकरणीयम्। लड्डुकायां यदि इच्छा वर्तते तत्कालेपि लड्डुका स्वीकरणीया, तावदेव। यदि मोक्षेच्छा वर्तते तर्हि सर्वत्रापि तत्क्षणे एव सर्वत्रापि विरागः भवेत्। प्रथमस्कन्धे तदुक्तं किल। युधिष्ठिरः किं कृतवान्? यस्मिन् क्षणे श्रीकृष्णः परलोकं प्रति प्रस्थितवान्, वैकुण्ठं प्रति श्रीकृष्णः प्रस्थितवान् इति यदा युधिष्ठिरः वार्तां श्रुतवान् अर्जुनमुखात्, तत्क्षणमेव सः वदति, मया इदानीं वैराग्यं स्वीकृतं, येन केनापि समम् अहं सम्भाषणमपि न करोमि इति अर्जुनादीन् प्रत्यपि सम्भाषणं न कृतवान्। झटिति सर्वं परित्यज्य अभिमन्युपुत्रस्य परीक्षित् राजः आसीत् किल, तस्य कृते राज्यभारं दत्त्वा मौनमाश्रित्य साक्षात् बदरिकाक्षेत्रं प्रति गतवान्। कुतः एवं करोति? तस्य मोक्षेच्छा वर्तते। अत एव सर्वत्र विरागः तेन अनुसृतः। यदि वैराग्यं नास्ति, मोक्षेच्छा यदि नास्ति, तर्हि अन्ये तदेव आगच्छति। अतः किमपि कर्तुं न शक्यते अस्माकं। यः कोऽपि भवतु, यदि तव मोक्षेच्छा वर्तते वा, एवं चेत् एवं करोतु इत्युच्यते। अहं तत्र इदानीं किं वर्तते पाश्चात्यदेशेषु बहवः जनाः, अहम् इदानीं पश्यामि इतस्ततः यत् बहवः जनाः स्वमनोकल्पितां किमपि धर्मं कुर्वन्ति। केचन वदन्ति, ओ अहम् ईश्वरः, अहमेव स्वम् ईश्वरं मन्ये, अहं किमपि इच्छामि तथैव करोमि। एवं अन्या चिन्तनानि वर्तते। जनाः पूर्णतया भ्रान्तः सन्ति। आमाम्, एतत् मम आश्चर्यजनकमेव। अहं पश्यामि यत् अतः मध्वशास्त्रे एवम् उच्यते,
सर्वेषां मोक्षः इति निश्चयो नास्ति। ये मनुष्योत्तमाः इति वर्तन्ते, योग्याः इति ये वर्तन्ते, तेषाम् एव मोक्षः उपलभ्यते। परन्तु कः योग्यः कः अयोग्यः इति अस्माकं न ज्ञायते। अहं योग्यो वा न वा इत्यपि अस्माकं न ज्ञायते। यदि अतः येषां मोक्षेच्छा वर्तते तैः एतदनुसरणीयं तावदेव। तदानीं सः योग्यः भवति। अतः अन्यान् उद्दिश्य भवान् रष्यन् देशीयः, भवान् पुनः उक्रेन् देशीयः, अमेरिका देशीयः, भवान् अयोग्यः कथं वा वक्तुं शक्यते? जीवस्य योग्यतां कः वा जानाति? केवलं वायुदेवः जानाति, ब्रह्मः जानाति। अस्माकम् अन्यजीवानां योग्यता न ज्ञायते। भवान् त्रिविक्रमदासः कस्मात् प्रदेशात् आगतः भवान्? उक्रेन् प्रदेश। भवान् अयोग्यः, गच्छतु। न वक्तुं शक्यते अस्माभिः। जीवस्य योग्यतां कः जानाति? ब्रह्मा जानाति केवलम्। अस्माकं ज्ञानं नास्ति। अतः सर्वेषाम् अवकाशः वर्तते। यः योग्यः वर्तते सः मोक्षं प्रति गच्छति। भक्तिं करोति मोक्षं गच्छति। भक्त्या त्वनन्यया शक्यः अहमेवं विदोऽर्जुन ज्ञातुं द्रष्टुं च तत्त्वेन प्रवेष्टुं च परन्तप इत्यत्र कुत्रापि एतद्देशीयः भवेत् अन्यदेशीयः भवेत् इति कुत्रापि नोक्तं। केवलं भक्त्या त्वनन्यया शक्तः यः भक्तः वर्तते सः मोक्षं प्राप्नोति। सः रष्यादेशीयो वा भवतु, उक्रेन् देशीयो वा, भारतदेशीयः, लङ्कादेशीयो वा भवेत्, यः कोऽपि भवेत्, भक्तश्चेत् मां प्रत्यागच्छति, अभक्तश्चेत् अत्रैव पतति, संसारे एव पतति। तदेव उक्तं कृष्णेन। कुत्रापि विदेशीयानां स्वदेशीयानां परदेशीयानाम् इति विभागः कुत्रापि न दृश्यते। अतः प्रह्लादः दैत्यजातीयः, मनुष्यजातीयः एव न, अथापि तस्य मोक्षप्रदत्तः। जटायुः वर्तते, प्राणिनां मध्ये परिगणितः, पक्षिणां मध्ये परिगणितः अयं जटायुः। सोऽपि मोक्षं प्राप्तवान्। शबरी वर्तते, सा स्त्री, तत्रापि जात्यां समुत्पन्ना सा, अथापि रामानुग्रहेण मोक्षं प्राप्तवती सा। एवञ्चेत् कः मोक्षं गच्छति कः न गच्छति एतद् ज्ञातं। यः भक्तः भवति सः मोक्षं प्राप्नोति, यः भक्तः न भवति सः मोक्षं नैव गच्छति। एतावदेव उक्तं शास्त्रेषु। अतः देशविभागः नैव करणीयः। एतद्देशीयः तद्देशीयः मास्तु, चिन्ता मास्तु इति उच्यते। अत एव अहं भागवतं पाठयामि। एतद्देशीयो भवतु, तद्देशीयः वा भवतु, एतद्देशीयः वा भवतु, अहं कथं जानामि भवतां योग्यतां? न ज्ञायते। एतद्देशीयाः सर्वे अत्र आगत्य भागवतं किं शृण्वन्ति? नैव शृण्वन्ति। अतः योग्यता ज्ञानं देशस्थरूपेण योग्यतां न ज्ञातुं शक्यते। यः भक्तः भवति सः मोक्षं गच्छति, यः भक्तः न भवति सः मोक्षं न गच्छति। अत एव प्रभुपादः विदेशं प्रति आगत्य तत्रापि श्रीकृष्णमतस्य प्रचारः, कृष्णभक्तिं सः स्थापितवान्। तत्रापि भक्ताः सन्ति,
तेऽपि गच्छन्तु मोक्षम् अस्माकं का हानिः ये भक्ताः भवन्ति ते गच्छन्ति ये अमेरिका देशे ये विद्यमानाः सर्वे किं भक्ताः सञ्जाताः वा नैव सञ्जाताः केचन केचन गच्छन्ति बहवः न गच्छन्ति परन्तु सर्वेषाम् अवकाशः प्रदातव्यः इति दृष्ट्या तत्र तत्र आगतवान् यतः अस्माकं योग्यता ज्ञानं नास्ति अस्माकम् अयं मोक्षं प्रति योग्यः न योग्यः कथं ज्ञायते न ज्ञायते अतएव हरये नमः इत्युच्यते अस्तु धन्यवादः हरे नमः धन्यवादः साधु धन्यवादः आचार्य। वास्